Jai Shri Krishna. The 24th Dashakam is composed in the Vritam called Shikarini. It contains 17 letters in each pada and a pass twice at the end of each 6th and 11th letter. हिरण्याक्षे पौत्री प्रवरवपुषा देव भवता हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भ कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्तं मधुरिपो विधातारङ्घोरं सखलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरल्लब्ध्वा धृप्तो जगदिह भवन्नायकमिदं परिक्षुन्धन्निन्द्रातहरत दिवं त्वामगयन्ते निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्धदितहृदये सूक्ष्मवपुषा न धन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भिया यातं मत्वा स खलु जितकाशीनिववृते ततोऽस्य प्रह्लाद समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेरधिगतभवद्भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरणदास्यन् निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिक्षिक्षच्चिरममुं गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वन् तव चरणभक्त्यैव ववृते अधीतेषु श्रेष्ठं किमिति परिपृष्टे ततनये भवद्भक्तिवर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजम् अतिरस्येत्यभिविधन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्ध सुबहुमतिथो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविदुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न पीडामभजत ततः शङ्काविष्ट स पुनरति दुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमसिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वत्स्तुतिपरं रुषान्धप्राहैनं कुलहतकस्ते फलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.